कल्याण विश्वद कल्याण वेंकटेश कल्याण विश्वद कल्याण
శ్రీవేంకట నివాసాయ శ్రీనివాసాయ తే నమః. హరి ఓం. శ్రీ గోవింద గోవింద గోవింద. అస్య శ్రీ భగవతో మహాపురుషస్య మహావిష్ణోః ఆజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయపరార్థే శ్వేతవరాహకల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భారతవర్షే భరతఖండే శకాబ్దే మేరోః దక్షిణే పార్శ్వే అస్మిన్ వర్తమానే వ్యావహారిక శ్రీ ఆదివరాహ క్షేత్రే వెంకటాచలే అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రియఃపతేః పురుషోత్తమస్య శ్రీభూమి నీలా సమేతస్య శ్రీ శ్రీనివాసస్వామినః కళ్యాణోత్సవం కర్మాంగం మమ గృహస్థులు వారి యొక్క గోత్రాన్ని మనసులో స్మరించుకోండి. వారి పేరు, ధర్మపత్ని పేరు, కుటుంబ సభ్యుల పేర్లు, అందరి పేర్లు మనసులో స్మరించుకుంటూ వారి వారి కోరికల్ని, ప్రార్థనల్ని స్వామివారికి విన్నవించుకోవాల్సింది. సహ కుటుంబానాం సహ పరివారాణాం సహ బాంధవానాం క్షేమస్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్యాణం అభివృద్ధ్యర్థం ఉత్తరోత్తర కైంకర్యాణం అభివృద్ధ్యర్థం శ్రీ శ్రీనివాసస్వామి కరుణ కటాక్ష వీక్షణ పరిపూర్ణ సిద్ధ్యర్థం లోకక్షేమార్థం కళ్యాణోత్సవం ఆచార్యముఖేన అహం కారయిష్యే. సర్వం శ్రీనివాసార్పణమస్తు. ज्योतिरसं तं ब्रह्म भूर्भुवस्वरम् अस्यां सुदौस्ते देवस्य भूतो नारायणस्य
श्रियः पदे पुरुषोत्तमस्य श्रीभूनीलासमेतस्य श्री श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्तण्डिलपरिवर्षणः सर्वोत्तन्द्रवशुद्धं शान्तत्थं स पुण्यावाचकर्मरिष्यन् आदौ निर्विघ्नानप्रसाप्यर्थं विश्वक्सेनाराधनं तदङ्गपूर्वे करकाराधनं करिष्ये ओं धारासुप्तश्रमांशेषु सरस्वरस्वरिभूतेषु अभोभिरुह्णन् बलिपादेश्ये ऋणां तागं सर्गं शर्मा इदमापस्वा शुभमा शान्ता शान्तमा शुभा शुभतमा पूता पूतमा पुण्या पुण्यतमा मेध्या मेध्यतमा अमृतां तरसाः पूता ब्रह्म पवित्रेण पूता सूर्यसरस्वी आपो वायुगं सर्वं विश्वाभूतान्यव प्राणावाप पशवापो नमापो उदवाप सम्राडापो विराडाप स्वराडाप छन्दागुष्यापो ज्योतिगुष्यापो यजुगुष्याप सत्यमाप सर्वादिवदापो भूर्भुवस्वरापो अस्मिन् कुम्भेङ्गा सरित्थनावाहयामि एतेषु दम्रणे सहस्रं ज्ञाः पाठापिताः पुत्रा तेभ्योऽन्द्रस्यतविष्णुरिष्वे देवां चन्द्रमतस्त्या वर्णमावाहयामि प्रियसमावाहयामि रक्ताम्बरमावाहयामि अधस्मृतिमावाहयामि वरुणाय नमः वरुणस्य इदमासनं वरुणाय नमः इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाच्यं समर्पयामि यते प्लुतस्त्रोत्र्याभरण उपवीतपुष्पगन्धधूपदीपालङ्कारार्थाः इमेक्षता सर्वोपचाराः सर्वतीर्थलं पुण्यं पावनं सर्वकारणं विष्णुपादोद्धवं शुद्धं सर्वमङ्गलदायिना करिष्यमाणसकर्मणा निर्घ्नेन समाप्यर्थं विश्वक्सेनाराधनं करिष्ये विश्वक्सेनं चतुर्बाहुं शङ्खचक्रसमन्वितं ज्याप्तिं सङ्केतं शुष्पदवाहनं पूर्वाषाढोद्धवं देवं दक्षिणामुपच्चेत् आग्नेयोस्मातिदामेत्वाश्वेदात्ममेतोत्सम्भोः वैराजन्ते सुतन्धत्तां प्रेक्षां दिशोभिधानावनादि या मे स्थान्दन्दान्दात् ओं भू पद्माकारुण्डले विश्वक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि तत्पत्नीं सूत्रोतीमावाहयामि वामे जामावाहयामि तत्पत्नीयस्यक्सेनस्येदमासनं विश्वक्सेनाय नमः इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाच्यं समर्पयामि सर्वोपचारार्थम् अक्षतान् समर्पयामि विश्वक्सेन स्मृतः राजा भगवान् सर्वकर्मणा तस्मान्यानुभासेता कर्मणान् विघ्नान्ति आरम्भे कर्मणान् पुष्टे विज्ञानान् समाप्य च कुर्यात् सुपरिवारस्य विश्वक्सेनस्य पूजनं भगवद्ब्रह्मणादः पुण्यः पुण्याहं वाचयिष्ये ओं वाचतां सुपुण्याहं करोमि कुरुष्वास्तप्रोक्षितमस्तु प्रजापति प्रेतां प्रेतां भगवान् प्रजापतिः शाम्यन्तु घोराणि शाम्यन्तु पापान् शाम्यन्त्वायतेः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापान् शाम्यन्त्वायतेः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापान् शाम्यन्त्वायतेः शुभानि वर्धन्तां वर्धन्तां शुभानि ओं मतो देवाः मन्त्रोतो विष्णुचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुरुचक्रमे त्रेधानदेवतं समूढमस्वागुंसरे त्रीणिपदाचक्रमे विष्णुगोपादाभ्यः ततो धर्माणि धारयन्ने विष्णोः कर्माणि पश्येतो अवृतानि पश्यसि इन्द्रस्य जसखाः तद्विष्णोः परमं पदं सदा पश्यन्ति सूर्यः दिवि वचक्षुरा तदं तद्विप्रासो वन्यवोजार्ध्रवागं दत्सविन्दते विष्णोर्जत्परमं पदं द्रविणोदा द्रविणशस्त्रस्य द्रविणोदा शरीरस्य प्रहिंसते द्रविणोदा विरवदुषण्णो द्रविणोधारास्ते दीर्घमायुः यत्पुण्यं नक्षत्रं तद्वत्करुविदोपविशं यदा वै सूर्योपदेति यद् नक्षत्रं नैति यावत् तत्सूर्यो गच्छेति यत् गण्यं पश्येति तावत् गृहीतकार्ये स्यात् पुण्याः यमकृते ओं भूः अतिपुरोक्तिष्ठायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्तण्डिलपरिवेशनाश्रोतन्त्रविषदत्तं शान्तत्वं सौज्ञावाचकर्मणि पुण्याहं ब्रवन्तो अब्रवन्तु पुण्यां कर्मणोऽस्तु कर्मणा पुण्यां ब्रवन्तो अब्रवन्तु पुण्यां कर्मणोऽस्तु कर्मणा पुण्यां ब्रवन्तो अब्रवन्तु पुण्यां कर्मणोऽस्तु स्वस्तिरिन्द्रोर्धस्वास्त्रः पूषा श्वेदाः स्वस्तिनस्तार्क्ष्वरिष्टिमिस्नो बृहस्पतिर्दधातु ओं भूः अतिपुरोक्तिष्ठायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्तण्डिलपरिवेशनाश्रोतन्त्रविषदत्तं शान्तत्वं पुण्यावाचकर्मणि स्वस्तिं ब्रवन्तो अब्रवन्तु कर्मणे स्वस्ति कर्मणा स्वस्तिं ब्रवन्तो अब्रवन्तु कर्मणे स्वस्ति कर्मणा स्वस्तिं ब्रवन्तो अब्रवन्तु कर्मणे स्वस्ति वृद्ध्यास्मव्ययनं संसद्यां तन्देवं मित्रधेयन्नोऽस्तु अनुराधान् हविषावर्ध्यन्तः शतञ्जीवें सदस्वीराः ओं भूः अतिपुरोक्तिष्ठायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्तण्डिलपरिवेशनाश्रोतन्त्रविषदत्तं शान्तत्वं सपुण्यावाचकर्मणि वृद्धिं ब्रवन्तो अब्रवन्तु कर्मरुद्धतां कर्मणा वृद्धिं ब्रवन्तो अब्रवन्तु कर्मरुद्धतां कर्मणा वृद्धिं ब्रवन्तो अब्रवन्तु कर्मरुद्धतां वृद्धिः समृद्धिः पुण्या समृद्धिः आपोहिष्टामयो भोस्तान ऊर्जेदातना मेहरणाय शिक्षे योपस्वतमरदस्तस्य भाजतेन उषतीर्व मात्रः तस्मारङ्गमावोय शिक्षयाय जन्मधा आपोजनेधाजनः हिरण्यवर्णाश्च पावकायाः जातः कस्य भोजाः सुन्दरः अग्निया गर्भन्धरे विरूपास्थानावश्यकुस्वना भवन्तु पवमानस्य वज्रः पवित्रेण विचर्षणिः अपोता सपनात्मा पुनन्तमादेवजनाः पुनन्तमनवोधिया पुनन्तविश्वायवः
जातवेदः पवित्रवती पवित्रेण ब्राह्म शुक्रेण देवतीज्यति अग्ने कृत्वा कृतगुम्रणु येन देवाः पवित्रेण आत्मानं प्रदेस्ताः तेन सहस्रधारेण पवमान्यः पुनन्तमां प्राजापत्यं पवित्रं तदोद्यां गम्भीरण्यं तेन ब्रह्मविदावयं पूतं ब्रह्म पुनीमहे इन्द्रस्तु निधि सहमाप्नातु सोमस्वस्त्यावृणस्तमीच्छाः यमो राजा प्रवणाभिः पुनात्मा जातवेदा मूर्जयन्त्वाप्नातु तच्छयोरावृणीमहे गातं यज्ञाय गातं यज्ञपदे दैवीः स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः वोर्धं च गातभेषजं षण्णोऽस्तुतिपदेः षण्चतुष्पदे ओम शांति शांति शांतिः प्राचाहान्ति देवार्थिजा मार्जयन्तां दक्षिणाजान्ति स्मासाः पितरो मार्जयन्तां प्रतीचाहान्ति शिग्रहाः पशवः मार्जयन्तां उदीचान्ति शाभोषदेवो वनस्पतयो मार्जयन्तां वोद्ध्वाजाहामिति यज्ञसंवत्सरो यज्ञपतिर्मार्जयन्ताम् अथोद्रात्रे नागेभ्यो मार्जयन्तां वास्तोहोष्पदेवजानि यस्वान् स्वावेशवानमिवभुवनः यत्ते महे प्रजनो शशनेतपदेशुष्पदे वास्तोहोष्पदे शग्मया सुंसदा ते सक्षेमहि शरण्यागातमत्याः आवक्षेमुदयोग्यवृन्नो यूयं पातस्तस्तविस्तानः अमीवः वास्तोहोष्पदे विश्वारूपाण्याविशन्ने तथा सेवयेदिनः अरुणय्यान् महत्वमहीयानात्मा गुहायानि तोष्यन्तोः तवः कदं वसति पीतशोको धातुः प्रददान् महिमानमीशं सप्तः प्राणाः प्रवन् सप्ताः सप्ताक्षः समितः सप्तजिह्वाः वरुणान्मा सक्सेनान्मः पुनः पाद्यार्जं समर्पयामि वरुणान्मा सक्सेनान्मधा भासा गुणोपरन्ताम्बूल स्वर्णपुष्पक्षणां समर्पयामि शोभनार्थं क्षमाय पुनरागमनाय च ओम षण्णोन् धत्तान्तु सौर्जतां स्वयं भरद्वयं तें दाय नागराजमावाहयामि सहस्रेशमावाहयामि शेषमावाहयामि अनन्तमावाहयामि प्रसरदेवताभ्यो नमः इदमासनम् इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाच्यं समर्पयामि
सर्वोपचारार्थम् अक्षतान् समर्पयामि। हरिः ॐ स्वस्ति नः मेधांशनाभगः स्वस्ति देवेतिर्नर्मः स्वस्ति पूषां सरोदातनः स्वस्ति द्यावाः पृथिवी सुवेतनाः स्वस्तेः वायुं बभ्रामहे सोमं स्वस्ति भुवनस्य स्पतिः बृहस्पतिं सर्वगणं स्वस्तेः स्वस्ते आदित्यासोः भवन्तनः विश्वेः देवानोः अद्या स्वस्तेः वैश्वानरो सरज्ञः स्वस्तेः देवाः वन्त्रिवः स्वस्तेः स्वस्ति नः रुद्रः पात्वमसः स्वस्ति मित्रावरुणः स्वस्ति पथ्यरेवती स्वस्ति नीन्द्रश्च अग्निश्च स्वस्ति नः इते कृधि स्वस्ति बन्धामनुचरेम सूर्या चन्द्रमसामिव पुनः दाघ्नता जानता सङ्गमे महि स्वस्ते नन्तार्क्षमरिष्ठनीमिं महद्भूतं वायुसं देवतानाम् असुरघ्नामिन्द्रासकं समत्सु बृहद्यसोनाभां वारुहेम अंहों च माङ्गिरा सञ्चयञ्च स्वस्त्याः त्रेयं मनसा यथाक्षं प्रेतपानिशरणं प्रपद्ये स्वस्तं बाधे शुभयन्नोऽस्तु शुभगं शुभम्।
मयि देवाद्रे नमाजन्ता मय्या शिरस्तमय देवोति देव्या होता रामचन्द्रपूर्वे मह्ये जन्तमयान् हव्यागोत सत्यां सौम्यास्तु ये नोमान् गाहं कथमचनाहं विश्वे देवासो अधिवोचता मे उद्ध्वन्यमानमस्यामेध्यां बाप्मानं वशमानस्यन्तु सूतकद्रेण सौम्या कृणद्धं वृष्णा होतिंसति अष्टाबन्धकं वृषणापितसं येन देवासो जन्यविष्क्रियाः जातवेदो भुवनस्वेते हिंसतपसोजनिषतेः अग्निमश्वत्था देव्यवागं शमीगर्भार्जनेन व्योमि अभूः उपावरोह जातवेदः पुनः आयुष्प्रियामरेमस्माः तेजस्रोति तेनोद्रोणे अग्नाया वितेर्नानो अविनाति निहतास्य वरिषि ऐतेन मुनिस्वानुतेन मुनिस्वा सरस्तेन मुनिस्वा देवदूतस्तुवा ब्रह्मज्ञान ब्रह्मसाधेमस्त्रचा वेनावः सबुद्ध्यापमा सविष्टा सश्चोन्मतस्वा ब्रह्माणमावाहयामि प्रजातिमावाहयामि पितामहमावाहयामि हिरण्यगर्भावाहयामि ब्रह्मस्येदमासनं सोमोऽधेनं सोमर्वन्तमा सोमो वीरङ्कर्मणं दातु साधन्यं स्थगं सभयं पितृश्रणं दातुस्मै सोमावाहयामि यज्ञाङ्गमावाहयामि इन्दुमावाहयामि चन्द्रमावाहयामि सोमस्येदमासनं ब्रह्मन् प्रोक्षिष्यामि प्रोक्षयज्ञं देवतापध्यत्तन्नागसविष्टेजमानोऽस्तु सप्तर्षीनागं सुतां मित्रलोकस्तत्रेवं यज्ञं यजमांसति ओं प्रोक्ष सोम प्रोक्षिष्यामि प्रोक्षयज्ञं देवतापध्यत्तन्नागसविष्टेजमानोऽस्तु सप्तर्षीनागं सुतां मित्रलोकस्तत्रेवं यज्ञं यजमांसति ओं प्रोक्ष पवित्रेः स वैष्णव्ये स यज्ञेः स वायुभूते स विष्णुर्मणसाभूते स यज्ञस्य पावनेस्तः परसरस पवित्रेः स वैष्णव्यो देवस्वेतपसोपना त्वच्छिद्रेण पवित्रेण वसोत् सूर्यस्तरस्मेरापो देवीरग्रे पुवोग्रे भुवोग्रें यज्ञं नेताग्रे यज्ञमत्यन्ततष्पान्द्रोन्तूर्ये यूयमिन्द्रनिद्धं तूर्ये प्रोक्षितास्ता विष्णुवेन्महाविष्णोस्तुभोसि दक्षिणता विष्णोस्तुभोसि पश्चिमस्सव दत्तान् दिवेभ्यः विष्णोस्तुभोसि उत्तरतपदेहि चेरिञ्जन्मसि विष्णोस्तुभोसि श्रुतासि घृतासि ध्रुवासि तारुणासि वानस्पत्यो देवेभ्यः सन्दस्वा ब्रह्मण्णवः प्रणेष्यामि यजमानवादं मिच्छा प्रणयज्ञं देवतावर्ध्यत्तन्नागसविष्टेजमानोऽस्तु सप्तर्षीनागं सुतां मित्रलोकस्तत्रेवं यज्ञं यजमांसति ओं प्रणय सोमापः प्रणेष्यामि यजमानवादं मिच्छा प्रणयज्ञं देवतावर्ध्यत्तन्नागसविष्टेजमानोऽस्तु सप्तर्षीनागं सुतां मित्रलोकस्तत्रेवं यज्ञं यजमांसति ओं प्रणय दक्षिणप्रेतो ब्राह्मीण तीर्थेन प्रजापतिमावाहयामि ब्रह्माणमावाहयामि इन्द्रमावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निमावाहयामि सोममावाहयामि अग्नि सोममावाहयामि प्रजापतिमावाहयामि ब्रह्माणमावाहयामि इन्द्रमावाहयामि वसुनावाहयामि मरुतमावाहयामि रुद्राणावाहयामि अपापस्पृश्य ओं श्री विष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यानावाहयामि शुनमावाहयामि पूषणमावाहयामि कक्षमावाहयामि कक्षदेवत सोमावाहयामि औपासनयज्ञमावाहयामि यज्ञदेश्वान् देवानावाहयामि सर्वदेवानावाहयामि आज्यभागे प्रजापतिष्ठन्नपामि इन्द्राष्टन्नपामि अग्नेष्टन्नपामि सोमाष्टन्नपामि अग्नेष्टन्नपामि सोमाष्टन्नपामि अग्नि सोमाहाभ्याञ्जष्टन्नपामि प्रजापतिष्ठन्नपामि ब्रह्मणेष्टन्नपामि इन्द्राष्टन्नपामि वसुभ्याष्टन्नपामि मरुद्भ्याष्टन्नपामि रुद्रेभ्याष्टन्नपामि अपापस्पृश्य ओं श्री विष्णुवेष्टन्नपामि मित्राष्टन्नपामि वरुणाष्टन्नपामि आदित्येभ्याष्टन्नपामि अश्वभ्याण्डष्टन्नपामि पूष्णेष्टन्नपामि कक्षाष्टन्नपामि कक्षदेव सोमाष्टन्नपामि औपासनयज्ञाष्टन्नपामि सर्वदेवेभ्याष्टन्नपामि आज्यं त्रिप्रतिश्रियामि चरुं त्रिप्रतिश्रियामि अग्ने ज्योतिषि समितस्य स्वाहा अमृतमसुवारणमसि अन्तर्दमुषान्तरधारातयः प्रतिष्ठरक्ष प्रतिष्ठारातयः चिक्पतिस्वाप्ना त्वच्छद्रेण पवित्रेण सोत् सूर्यसरस्वती स्वाहा वाक्पतिस्वाप्ना त्वच्छद्रेण पवित्रेण सोत् सूर्यसरस्वती स्वाहा देववस्त्वत्ना त्वच्छद्रेण पवित्रेण सोत् सूर्यसरस्वती स्वाहा मूलाग्राभ्यङ्कतस्पर्शयित्वा अध्यच्च अक्षताम् आज्यान् चरुभिः अक्षता च चरुभिरिमामे ज्येष्ठगाधेनस्तन्वेका च शतं च सहस्रं चायतं च नीतं च वेदं च निर्पदं च समुद्राष्टमद्यञ्चान्तस्यापराधस्य मामे ज्येष्ठगाधेनस्तन्तु वायवेन्मः कुबेरान्मः ईशानान्मः ब्रह्मणेन्मः सोमान्मः अग्नेन्मः जातवेसेन्मः सहोत्सेन्मः वृप्रसेन्मः पंक्तिरासेन्मः विसर्प्रियन्मः वैश्वानरायन्मः अग्निपुरुषान्मः अजैर्मुनिस्वा नुतेर्मुनिस्वा सरस्तेर्मुनिस्वा देवीदप्रसवा षष्ठसहस्राः नितमक्षयमुद्भतमानया अन्त्यद्मात्मा जातवेदस्येनेद्वसहोदयजयद्वदयजास्मान् प्रजाभ्युद्रमोत्सेनान्नाद्येन समेधया अस्मिन् औपासनागुण्डे ब्रह्मणसंस्थम् आदास्ये आदस्व समेधे स्वाहा वायुव्याधाग्नेयान्तं
प्रजापतये स्वाहा नित्यादिशानान्तमिन्द्राय स्वाहा अग्नि स्वाहा सोमाय स्वाहा अग्निसमाभ्यां स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा इंद्राय स्वाहा वसुभ्य स्वाहा मरुद्भ्य स्वाहा रुद्रेभ्य स्वाहा अपोपस्पृश्य ओम श्री विष्णवे स्वाहा बृहस्पतये स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा शुभ्याग स्वाहा पूष्णे स्वाहा क्षाय स्वाहा कक्षदेवत सोमाय स्वाहा औपासने यज्ञाय स्वाहा यज्ञेदिष्वेभ्यो देवेभ्य स्वाहा सर्वदेवेभ्य स्वाहा द्रव्याभिगार्य ओम भू स्वाहा ओम भू स्वाहा ओम सु स्वाहा ओम भूर्भुव स्वाहा तेन मुखस्थाः नमते नमस्ताः सरस्ते नमस्ताः दिशतप्रासाभिः ओम भूः त्रिपुरात्मष्टायां स्यां श्रीनिवासस्वामिनः वैवाहिकोत्सर्वाङ्गम् आघार होमान्ते सर्वमन्तरविर्यातरणात् प्रायस्तात् तमुतो देवादि वैष्णवं करिष्ये ऐतेन निस्वा नमतेन निस्वा सरस्तेन निस्वा देवतपस्वा ओम मतो देवाः वन्द्रतो विष्णुचक्रमे पृथिव्या सप्तधां विस्वाहा इदं विष्णुचक्रमे त्रयधानदेवदं समूढमस्वां श्रे स्वाहा त्रीणिपदाभिचक्रमे विष्णुगोपादाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णो कर्माणि विश्वेदोः वृतानि विश्वसि इन्द्रस्य सखा स्वाहा तद्विष्णोः परमं पदं सदा पुष्पन् सूर्यः दिवि वचक्षुरादग् स्वाहा तद्विप्रासो पुण्यवो जाध्रुवागं तत्सविन्दते विष्णोर्जत्परमं पदग् स्वाहा ओम भू स्वाहा ओम भो स्वाहा ओम सो स्वाहा ओम भूर्भुव स्वाहा ऐतेन मुखस्थाः नमतेन मुखस्थाः सरस्तेन मुखस्थाः देवहूतः प्रासाभिः చూచి నీ పెండికి సోవాన పాడిముగాక నీ చేతలిట్టివని మేమెంచ
पंचदकं शुद्धं वन्दे श्रीविघ्नोर्णवम् अथ भगवतो महापुरुषस्य श्रीमदादिनारायणस्य अचिन्त्यापरिशक्त्या भ्रियमाणस्य महाजलौघस्य मध्ये परिभ्रमणानाम् अनेककोटिब्रह्माण्डानां जगतमे पृथिव्यप्तेजवायुवाकाशाहङ्कारमदव्यक्ताख्या सप्तावर्णेरावृते अस्मिन् महति ब्रह्माण्डे आधारशक्ति श्रीवराह कूर्मानन्ताष्टदिग्गजोपरि प्रतिष्ठितानाम् अतल वितल सुतल नितल प्रतल महातल सातल तलातल सप्तपातालाक्ष सप्तलोकानां बुद्धभागे भूलोक भवर्लोक सुवर्लोक महर्लोक जनालोक तपोलोक सत्यलोकाख्य षल्लोकानां अधोभागे महानारायमाणस्य पणिराजस्य शेषस्य सहस्रफणामणिमण्डलमण्डिते ऐरावत पुण्डरीकवामन कुमुदाञ्जन पुष्पदन्त सार्वभौम सुप्रतीकाख्याष्टदिग्दण्डि सुण्डादण्डोत्तम्बिते अमरावती तेजोवती संयमनी रक्षोवती सिन्धुमती गन्धवत्तलकावती यशोवती इति अष्टदेवपुरी विराजिते इंद्राग्नि यवनिरित्य वर्णवायु कुबेरेशानाख्य अष्टलोकबालकपरिपालिते लोकालोकजलवलयिते लवणेक्षुसरा सर्पितधिक्षीरशुद्धोदकाख्य सप्तार्णवपरिवृते जम्बूप्लक्षकुचक्रमुञ्च सकदान्वले पुष्कराकाख्य सप्तद्वीपद्वीपति माहेन्द्रमलय सह्यदृक्तमदृक्तमद्विन्द्यपारयात्राख्य सप्तकुलपर्वतविराजिते भारतकिम्पुरुषहरीलावतभद्राश्वकेतकमालकरमणक कुर्वर्षाख्य नववर्षाणां मध्ये भरतवर्षे महासरोर्हाकार पञ्चाशत्कोटियोजन विस्तीर्ण भूमण्डले लक्षयोजन विस्तीर्ण जम्बूद्वीपे दण्डकारण्ये प्रजापतिक्षेत्रे कर्मभूमौ अवन्ति कुरुक्षेत्रादि समभूमध्यरेखायाः पूर्वदिग्भागे श्री आदिवराह क्षेत्रे मम अनेक जन्मसु हे जन्मनि च एतक्षणपर्यन्तं बाल्ययौवनकौमारवार्धिकेषु रहस्य प्रकाशे च आवृत्त अनावृत्त महापातकादि समस्त दुरितक्षयार्थं दशपूर्वेषां दशापरेषां मत्वंस्यानां मातृवंस्यानां सर्वेषां पितॄणां कुम्भीभागलोहितदामा सङ्घातव कालसूत्रादि विदेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य तले सूर्यमण्डलपर्यन्तं कुतराशीर्वसहस्रावसाने एकैकतिलाभृषक्रमेण सर्वदा सुसंहितकाले श्रीहरिलोके निवासिध्यर्थं त्रीणि अग्निष्टामद्रात्ताप्तोर्याम शान्तवनवाजपेयपौण्डरीकाश्वमेधादि तदकृत पुण्यफलावात्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सारूप्य सामीप्य सायुज्य चतुर्विधमोक्षफलसिद्ध्यर्थं परव्यूह अन्तर्यामि अर्चावतार स्वरूपरुणैः भृग्वादिभिर्मन्वादिभिर्दिव्यवैष्टादिरुक्तग्रह कन्यादानकल्पोक्त कन्यादान महादानं करिष्ये। अस्य श्रीमदादि नारायणस्य अनेककोटि ब्रह्माण्ड नायकस्य अनंत कल्याण गुणगण गांभीर्यस्य दिव्यमंगल विग्रहस्य शंखचक्र गदा पद्मांकित कोटि सूर्य प्रकाशकस्य श्रीमतो वैकुंठ नायकस्य श्रीमद्वैखानस आगमोक्त प्रकारेण आंगीर्द बारहस्पत्य भारद्वाज त्रयार्षे प्ररान्वित भारद्वाज गोत्रोद्भवस्य परव्यूह अंतर्यामि अर्चावतार रूपस्य श्री महाविष्णोः परब्रह्मणोर्नप्त्रे आंगीर्द बारहस्पत्य भारद्वाज त्रयार्षे प्ररान्वित भारद्वाज गोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृति स्वकीयबाणस्य त्रिगुणात्मकस्य गुणत्रयकर्मणो ख्यातिवशात् उत्पत्तिस्थितिले कारणभूतस्य श्री महाविष्णोः परवासुदेवशर्मणः पौत्राय आंगीर्द बारहस्पत्य भारद्वाज त्रयार्षे प्ररान्वित भारद्वाज गोत्रोद्भवस्य समस्त देवतागण निकुट मकुट मणिगण विजृंभित पादारविन्दस्य श्री महाविष्णोः आदिनारायण शरणः पुत्राय आंगीर्द बारहस्पत्य भारद्वाज त्रयार्षे प्ररान्वित भारद्वाज गोत्रोद्भवाय भक्तलोक परिपालनाय किरीटहार केयूर दिव्याभरण भूषिताय कौस्तुभालंकृताय दिव्यपीतांबरधराय निजावताराय स्वर्णगरुडवाहनारूढाय अचिंत्य दिव्याद्भुत नित्ययौवन स्वाभावलावण्य तेजो रत्नाकराय
अखिल शाखाध्यायिनो श्रवण नक्षत्रे मकर रासु जाताय श्री श्रीनिवास स्वामी परब्रह्मणे वराज ऋग्यजुस्सामधर्वण सकल वेदाध्यायिनीं भार्गवच्चवनाप्नुवाणारुद्रपञ्चार्षे पुरान्त भार्गवसगोत्रोद्भवीं सर्वालङ्कारवतीं सुराङ्गना संसेविता पादारविन्दां श्री महाविष्णोः वक्षस्थलनिवासिनीम् अनन्तगुणात्मिकां भृगोत्सङ्कल्पतनयां भार्गवीम् उत्तरफल्गुनी नक्षत्रे कन्यारासु जातायां श्री श्रीदेवी नाम्नीम् इमां कन्यां ऋणीत्वमे दास्यामि ऋग्यजुस्सामधर्वण सकल वेदाध्यायिनीं काश्यप आवत्सारणे ध्रुवत्रयार्षे प्ररान्त काश्यपसुगोत्रोद्भवीं सर्वालङ्कारवतीं सुराङ्गना संसेविता पादारविन्दां श्री महाविष्णोः अत्यन्तमनोहरीं कश्यप प्रजापतेः सङ्कल्पतनयां काश्यपीं रेवती नक्षत्रे मीनरासु जातायां श्री भूदेवी नाम्नीम् इमां कन्यां ऋणीत्वमे दास्यामि कन्यां कनकसम्पन्नां कनकाभरणेर्तां दास्यां विष्णवे तुभ्यं ब्रह्मलोकं जिगीर्षया सालङ्कृतां मां साध्वीं सुशीलाय सुमेधसे प्रेतोऽहं प्रेक्षामि सर्वकाम्यार्थसिद्धये विश्वम्भरा स्वरूपा सद्गुण्य सर्वदेवताः इमां कन्यां प्रदास्यामि प्रीणातु कमलापतिः कन्यादानसमुहूर्तोऽस्ति भवन्तु महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु।
तन्त्रयो वेद अन्वसृज्यन्त तान् हस्ते कुरुत अथा सीता सावित्री सुमङ्गलीर्यं मधुरिमागुं समेतपश्यत सौभाग्यमत्वै दत्त्वायाधास्तं विपरेतन श्रिये जातश्रिय निर्याय श्री अम्बुजोचरदिभ्यो दाति श्री अम्बसानामृतत्वमायन् भवन्ति सत्या समिधां तद्रौः श्रीदेव्यै नमः माङ्गल्यधारणसमुहूर्तोऽस्ति भवन्तो महान्तो निर्णन्तु सुमुहूर्तोऽस्तु स्वस्तिदा विशस्पतिर्रत्रः मतोऽसि ऋषेन्द्रः परहेतनस्तस्तिदा भयङ्करः मेधिनी देवी वसुन्धरा स्यात् वसुधा देवी वासवी ब्रह्मवर्चसः पितॄणां श्रोत्रञ्चक्षुर्मणः भूदेव्यै नमः माङ्गल्यधारणसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु गोविन्द गोविन्द हरि गोविन्द దేవుడొక్కడే మాకు దిక్కుగాని దేవుడొక్కడే మాకు దిక్కుగాని కావనెవరును లేరు కథలింతే కాని దేవుడొక్కడే మాకు దిక్కుగాని కావనెవరును లేరు కథలింతే కాని దేవుడొక్కడే మాకు దిక్కుగాని దిక్కుగాని గోవింద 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 పచ్చి ఒళ్ళు మోచితిమి పాపమెల్లా చేసితిమి హెచ్చిన మీదటి శుద్ధులు ఏటివో కాని పచ్చి ఒళ్ళు మోచితిమి పాపమెల్లా చేసితిమి హెచ్చిన మీదటి శుద్ధులు ఏటివో కాని రచనబడే మా గుట్టు రమణుల చేతబెట్టు గోవింద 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 రచనబడే మా గుట్టు రమణుల చేతబెట్టు అచ్చమై ఇందుకు పరిహరమేదు కాని దేవుడొక్కడే మాకు దిక్కుగాని కావనెవరును లేరు కథలింతే కాని దేవుడొక్కడే మాకు దిక్కుగాని దిక్కుగాని तेजमानोभिर्भिः अहेडमानोवर्णेः बोधृशं समानाय प्रमोषि स्वाहा तन्नाग्नेवृणस्य विद्वान् देवसेडो वयाश्रेष्ठाः यजुष्ठो वन्यतमसोषिदानं विश्वाद्वेषागं सुप्रमुत्र स्वाहा तत्तन्नाग्नेयमो भवति नेतिस्वास्यावसोऽव्युष्टौ अवयक्षुणवर्णं राणो विहेमृडिगं सुहोनेति स्वाहा त्वमग्ने अयास्त्यासन्मनसायतः अयासन् हव्यमूषेयानो देहि वेजग स्वाहा ओं भू स्वाहा ओं भो स्वाहा ओगं सो स्वाहा ओं भूर्भुवः स्व स्वाहा ऐते नमः स्वाहा नमते नमः स्वाहा सरस्वते नमः स्वाहा देवदेवताः प्रासावीः ओं भूर्भुवस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सवकर्माङ्गं लाजहोमं करिष्ये ऐते नमः स्वाहा नमते नमः स्वाहा सरस्वते नमः स्वाहा देवदेवताः प्रसुवा इमां लाजान्ते आज्यमभिगार्य
इमां लाजानोपामि समृद्धिकरणान्वम तुभ्यन्त संवरणां सदग्निरणमन्यताम् यन्नार्यमब्रूते अग्नौ लाजानोपन्ति दीर्घायुरस्तरेपतिरेधन्ताम् ज्ञातयो मस्वाहा उदाजुषा स्वायुषो दोषिदेनागुम्रसेनोत्तर्जन्यस्य सुष्मेण दस्थामुदागम् अनु विश्वावदत्वयाव्यं धारावदन्यायव अतिगाहे महेद्विषः इमां राजानोपामि समृद्धिकरणान् मम तुभ्यन्त संवरणां तदग्निरणमन्यताम् यन्नार्यवब्रूते अग्नौ राजानोपन्ति दीर्घायुरस्तरेपतिरेधन्ताम् ज्ञातयो मस्वाहा उदाजुषा स्वायुषो दोषिदेनागुम्रसेनोत्तर्जन्यस्य सुष्मेणो दस्थामुदागम् अनु विश्वावदत्वयाव्यं धारावदन्यायव अधिगाहे महेद्विषः इमां राजानोपामि समृद्धिकरणान् मम तुभ्यन्त संवरणां सदग्निरणमन्यताम् यन्नार्यवब्रूते अग्नौ राजानोपन्ति दीर्घायुरस्तरेपतिरेधन्ताम् ज्ञातयो मस्वाहा उदाजुषा स्वायुषो दोषिदेनागुम्रसेनोत्तर्जन्यस्य सुष्मेणो दस्थामुदागम् अनु विश्वावदत्वयाव्यं धारावदन्यायव अधिगाहे महेद्विषः ओम भूस्वः ओम भूस्वः ओम स्वस्वः ओम भूर्भुवस्वः ऐतेन मुग्गस्थाः नमतेन मुग्गस्थाः सरस्तेन मुग्गस्थाः देवसुतः प्रासाभिः ओम भूः अतिपुरोज्ञष्टायामस्य अहं श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं लाजहोमान्ते स्वरमन्त्रपर्यात्रणात् प्रायस्तात् मतो देवायतु वैष्णवं करिष्ये ऐतेन मुनिस्वा हनुमतेन मुनिस्वा सरस्तेन मुनिस्वा देवी तपस्वा ओम मतो देवाः वन्दनतो विष्णुचक्रमे पृथिव्या सप्तधाम विश्वाहा इदं विष्णुचक्रमे त्रेधानदेवतं समूढमस्वं सुरे स्वाहा त्रीणिपदाब्जक्रमे विष्णुगोपादाभ्यः तदोधर्माणि धारयन् स्वाहा विष्णोः कर्माणि विस्तृतोः वृतानि इन्द्रस्य जसखा स्वाहा तद्विष्णोः परमं पदं सदा संसूर्यः दिवि वचक्षरादग्स्वाहा तद्विप्रासो पुण्यवोजार्ध्रभागं दशविन्दते विष्णोर्जत्रमं पदग्स्वाहा ओम भूस्वः ओम भूस्वः ओम स्वस्वः ओम भूर्भुवस्वः तेन मुग्गस्थाः नमतेन मुग्गस्थाः सरस्तेन मुग्गस्थाः देवताप्रासाभिः ओम भूः अतिपुरोक्तमष्टायामस्य अहं श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं कर्मसाफलतां पृष्ठातन्त्रं करिष्ये ऐतेन मुनिस्वा नमतेन मुनिस्वा सरस्तेन मुनिस्वा देवतपस्वा यतस्य कर्मणोत्तरीर्तं विद्यानं महागरम् अग्निस्सष्टशतातङ्गतोत्स स्वाहा अग्नेः षष्ठगते स्वताहतावतेनाङ्कामानागसमुद्रित्रे स्वाहा अग्नेये स्वाहा अग्नेन्नादाय स्वाहा अग्नेन्नमते स्वाहा प्रजापते स्वाहा इन्द्राय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा सर्वाभ्यो देवताभ्यः स्वाहा सर्वत्रैवादिष्टं सर्वत्रैवानाष्टं देवतमस्मै स्वाहा अग्नेः षष्ठगते स्वाहा वास्तुपते नमो वास्तुपते स्वाहा यन्मात्रम् इन्दाभूदग्निक्तत्पुनराः जातवेदाभिषेचे स्वाहा पुनरग्निश्चक्षुरात्मनेन्द्र बृहस्पतिः पुनन्व्यश्वायं चक्षात्मक्षो स्वाहा इष्टेभ्यः स्वाहा वषडनिष्ठेभ्यः स्वाहा बेजन्दृष्टे स्वाहा निष्कृत्यै स्वाहा द्योराध्ये स्वाहा देवेभ्यः स्वाहा धनुभ्यः स्वाहा वृद्धे स्वाहा समृद्धे स्वाहा सरसमुद्धे स्वाहा यदोस्यधिमे स्वाहा समितेजोस्तेजोमयदे स्वाहा यमस्सधिमे त्योर्मे पाहि स्वाहा सूर्यसधिमे चक्षुर्मे पाहि स्वाहा सोमसधिमे चित्तमे पाहि स्वाहा वायोर्धिमे प्राणान्मे पाहि स्वाहा ब्रह्मणो धीमे बुद्धिमे पाहि स्वाहा सप्तते अग्ने समित सप्तैः सप्त सप्ताम प्रियाणि सप्ताहोत्रा सप्तात्वा इति सप्तयो निरावृण स्वागतेन स्वाहा अग्निर्भुक्तं वेदर्भुक्तं द्योर्भुक्तं पृथिवीभुक्तं वोषधे वनस्पतिं दर्वास्य भुक्तम् अग्निर्जीर्णं वेद जीर्णं द्योर्जीर्णं पृथिवी जीर्णं वोषधे वनस्पतिं दर्वास्य जीर्णं स्वाहा समन्तां भविष्यावतेन समादित्यैर्समृद्धिः समिन्द्रेण विश्वेभिर्देवेभिरन्तां दिव्यं नव यच्छद स्वाहा सप्तते अग्ने समित सप्तैः सप्तशे सप्ताम प्रियाणि सप्ताहोत्रा सप्तात्वा इति सप्तयो निरावृण स्वागतेन स्वाहा अग्निस्त्रिपदो वेदस्त्रिपदो देवस्त्रिपदो बुधेस्त्रिपदो ब्रह्माद्यास्त्रिप्यन्तां वषदनुस्पुन्द्रास्त्रिप्यन्तां मेदक्षप्रदा महाप्राप्ता महासाक्षिमस्तत्रिप्यन्ताम् ऐतेन मुखस्थाः हनुमतेन मुखस्थाः सरस्तेन मुखस्थाः देवताप्रासाभिः पवित्रं पवित्रं मे भूयात् स्वाहा पूर्णमसि पूर्णं मे भूयात् स्वाहा सदस्य सन्मे भूयात् स्वाहा अक्षतमक्षिचोमि अक्षमा मे चेष्टाः प्राच्याः देवार्च्या दक्षिणता विष्णु सदनमति पश्चिमता विष्णु सदनमति
प्राच्यां विष्णोः सदनमसि सर्वाण्यान् समूह्य ग्रन्थिं विसृज्य अद्भ्यः प्रोक्ष आप्यायन्त्वामिति जुहोति। आप्यायन्त्वामापवोषधयो मरुदां प्रषदयश्च दिवं गच्छततो नोरुष्टमेरे स्वाहा। शुद्ध्यन्तां देवसदनं भूतिस्माते लभते नित्यं सर्वयज्ञकृतं भवेत्। अग्निमारुतयोद्भूतिः आदित्यः सोमो नमः। त्रियायुषं जमदग्ने कश्यपस्य त्रियायुषं प्रदेवानां त्रियायुषं तन्मे अस्तु त्रियायुषं दीर्घायुत्वाय। दीर्घायुत्वाय बलाय शताय शतं च वर्षे त्र्यायुषं साधना महेरणायुक्ते योगसुरमादस्तवादेतेन पुषतीरिव मातरः तस्मार्गमापोष्यायुनः आपोजनेथाजनः प्रत्येकज्ञेतेनाहं तेजस्वी भूयासं हरस्ति भूयासं मयि मेधां मयि प्रजां मे अग्नितेजो दातु मयि मेधां मयि प्रजां मयि इन्द्रियं ददातु मयि मेधां मयि प्रजां तस्मै वृद्धात्मना वा भवति स्वभावात् करोमि यत् सकलं परस्मै श्रीमन्नारायणाय समर्पयामि। ब्रह्मणे नमः। ब्रह्मणे नमः। सोमाय नमः। यथास्थानं यथास्कं प्रेषयामि। अग्निपुरुषाय नमः। सर्वं श्रीभुवनीलासमे श्रीनिवासार्पणमस्तु। ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಅರ್ಚಕ ವರೇಣ್ಯರು ಅಗ್ನಿದೇವರಿಗೆ ನೈವೇದ್ಯವನ್ನು ಸಮರ್ಪಿಸಿ ಬಹಳ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಸರ್ವವನ್ನು ಕೂಡ ಆ ಭಗವಂತನಿಗೆ ಅರ್ಪಿಸಿ ಕರ್ಮದ ಶುದ್ಧತೆಯ ಸಂಪಾದನೆಯನ್ನು ಮಾಡಿದ್ದಾರೆ. ಅದಾದ ನಂತರ ಆಲಯ ಸಂಪ್ರದಾಯ ಶ್ರೀ ವೈಷ್ಣವ ಸಂಪ್ರದಾಯಕ್ಕೆ ಸಂಬಂಧಪಟ್ಟಂತಹ ವಾರಣ ಮಾಯರೆಂಬೆಂಬುವಂತಹ ಕಾರ್ಯಕ್ರಮ ಅತ್ಯಂತ ಶ್ರದ್ಧೆಯಿಂದ ಅನ್ನಮಾಚಾರ್ಯ ವಂಶಸ್ಥರು ಒಂದು ಕಡೆ, ದೀಕ್ಷಾ ವಸ್ತ್ರಧಾರಿಗಳಾದಂತಹ ಅರ್ಚಕರು ಮತ್ತೊಂದು ಕಡೆ ಎದುರು ಬದಲಾಗಿ ಕುಳಿತುಕೊಂಡು 2 ತೆಂಗಿನ ಕಾಯಿಗಳನ್ನು ಉರುಳಿಸಿಕೊಳ್ಳತಕ್ಕಂತಹ ದೃಶ್ಯವನ್ನು ನಾವೆಲ್ಲರೂ ಕೂಡ ನೋಡುತ್ತಿದ್ದೇವೆ. ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಈ ಕಾರ್ಯಕ್ರಮವನ್ನು ನೆರವೇರಿಸಿಕೊಟ್ಟಿರತಕ್ಕಂತಹದ್ದು. ಅದಾದ ನಂತರ ಮಾಲಾ ಪರಿವರ್ತನೆ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯವನ್ನು ನಾವು ನೋಡುತ್ತಿದ್ದೇವೆ. ಮಾಲಾ ಪರಿವರ್ತನೆ ಅನ್ನುವಂತಹದ್ದು ಸ್ವಾಮಿಯ ಕೊರಳನ್ನು ಅಲಂಕರಿಸಿದಂತಹ ಗಜಮಾಲೆಯನ್ನು ಅರ್ಚಕವರೇಣ್ಯರು ಬಹಳ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಅಖಿಲಾಂಡ ಕೋಟಿ ಬ್ರಹ್ಮಾಂಡ ನಾಯಕನನ್ನು ಪ್ರಾರ್ಥಿಸುತ್ತಾ ಶ್ರೀದೇವಿ ಅಮ್ಮನವರ ಕೊರಳಿಗೆ ಅರ್ಪಿಸುತ್ತಾರೆ. ಪುನಃ ಅದೇ ಮಾಲೆಯನ್ನು ತೆಗೆದುಕೊಂಡು ಶ್ರೀನಿವಾಸ ದೇವರಿಗೆ ಅರ್ಪಿಸಿ ಪುನಃ ಅದನ್ನು ಭೂದೇವಿಗೆ ಅರ್ಪಿಸುತ್ತಾರೆ. ಹೀಗೆ ಒಂದೇ ಮಾಲೆಯನ್ನು ಪರಸ್ಪರ ಬದಲಾವಣೆ ಮಾಡುವುದರ ಮುಖಾಂತರ ಮಾಲಾ ಪರಿವರ್ತನೆ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯವನ್ನು ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ ನೆರವೇರಿಸಿಕೊಡುವಂತಹದ್ದು. ಹೀಗೆ ನಾವೆಲ್ಲರೂ ಕೂಡ ಜಗದೊಡೆಯನ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಭಾಗಿಗಳಾಗಿ ಸ್ವಾಮಿಯ ಪರಮಾನುಗ್ರಹಕ್ಕೆ ಪಾತ್ರರಾಗುತ್ತಿದ್ದೇವೆ. ಇದು ಭಾಗ್ಯ, ಇದು ಭಾಗ್ಯ, ಇದು ಭಾಗ್ಯವಯ್ಯ ಎಂಬುದಾಗಿ ದಾಸರು ತಿಳಿಸಿದಂತೆ ಭಗವಂತನ ಉತ್ಸವದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ಳುವಂತಹ ಭಾಗ್ಯವನ್ನು ಇಂದು ನಾವೆಲ್ಲರೂ ಕೂಡ ಪಡೆದುಕೊಂಡಿದ್ದೇವೆ. ಇಂತಹ ಭಾಗ್ಯಕ್ಕೆ ಕಾರಣ ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ಭಕ್ತಿ ವಾಹಿನಿಯವರು. ಯಾಕಂದರೆ
ನಮ್ಮ ಮನೆಯಲ್ಲಿ ಕುಳಿತುಕೊಂಡೇ ನಾವು ಈ ಕಾರ್ಯಕ್ರಮವನ್ನು ನೋಡುವ ಭಾಗ್ಯವನ್ನು ಪಡೆದುಕೊಂಡಿದ್ದೇವೆ. ಇಲ್ಲದಿದ್ದರೆ ಇಂತಹ ಅದ್ಭುತವಾಗಿರತಕ್ಕಂತಹ ಉತ್ಸವವನ್ನು ಇಷ್ಟು ದೂರ ಬಂದು ನಾವು ನೋಡುವಂತಹ ಅವಕಾಶ ಪ್ರತಿ ಸಮಯವೂ ಕೂಡ ಇರುವುದಿಲ್ಲ. ಆದರೆ ಈಗ ನಾವು ಅಂತಹ ಭಾಗ್ಯವನ್ನು ಪಡೆದುಕೊಂಡಿದ್ದೇವೆ ಎಂದರೆ ಭಗವಂತನ ಪರಮಾನುಗ್ರಹ ನಮ್ಮೆಲ್ಲರ ಮೇಲಾಗಿದೆ. ಶ್ರೀದೇವಿ ಭೂದೇವಿ ಸಹಿತನಾದ ಜಗದೊಡೆಯನನ್ನು ನೋಡಿದಂತಹ ಭಕ್ತರಲ್ಲಿ ಆನಂದ ಅತ್ಯಧಿಕವಾಗಿ ಚಪ್ಪಾಳೆಯನ್ನು ತಟ್ಟುತ್ತಿದ್ದಾರೆ. ಕೈಗಳನ್ನು ಮೇಲೆತ್ತಿ ನಮಿಸಿ ತಮ್ಮ ಆನಂದವನ್ನು ಅಭಿವ್ಯಕ್ತಗೊಳಿಸ್ತಾ ಇದ್ದಾರೆ. ಅದಾದ ನಂತರ ಶ್ರೀದೇವಿ ಭೂದೇವಿ ಸಹಿತನಾದ ಜಗದೊಡೆಯನಿಗೆ ಅಕ್ಷತಾರೋಪಣ ಕಾರ್ಯಕ್ರಮ, ಕರ್ಪೂರ ನೀರಾಜನದ ಸಮರ್ಪಣೆ, ಅದಾದ ನಂತರ ಸಹಾಯ ಮಾಡಿದಂತಹ ಅರ್ಚಕರಿಗೆ ಸನ್ಮಾನ ಮಾಡುವುದರೊಂದಿಗೆ ಕಾರ್ಯಕ್ರಮ ಪರಿಸಮಾಪ್ತಿ ಆಗ್ತಿದೆ. ಸರ್ವೇ ಜನ ಸುಖಿನೋ ಭವಂತು, ಸಮಸ್ತ ಸನ್ಮಂಗಳಾನಿ ಭವಂತು, ಸರ್ವೇಪಿ ಸುಖಿನಃ ಸಂತು, ಸರ್ವೇ ಸಂತು ನಿರಾಮಯಾಃ, ಸರ್ವೇ ಭದ್ರಾಣಿ ಪಶ್ಯಂತು, ಮಾ ಕಶ್ಚಿತ್ ದುಃಖ ಭಾಗ್ ಭವೇತ್. ಹರೇ ಶ್ರೀನಿವಾಸ ರಮಾರಮಣ ಗೋವಿಂದ ಗೋವಿಂದ, ಧರಾರಮಣ ಗೋವಿಂದ ಗೋವಿಂದ, ಸಪ್ತಗಿರಿವಾಸ ಶ್ರೀ ಶ್ರೀನಿವಾಸ ಶ್ರೀ ವೆಂಕಟೇಶ ಗೋವಿಂದ ಗೋವಿಂದ. తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. సిగ్గుబడి పెండ్లి కూతురు, పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు.